आचार्य द्वितीय खंड है, साहित्य विभाग है। तृतीय प्रश्न पत्रम नेषद महाकाव्य। डॉक्टर सीताराम शर्मा प्रोफेसर आचार्य विभाग अध्यक्ष से नेषद महाकाव्य एकम श्रेष्ठ महाकाव्य संस्कृत साहित्य। अत्र काव्यस्य प्रयोजनं किम इति विषये चर्चां कुर्मः। यद्यपि सर्वे जानन्ति यत् मनुष्याणां स्वाभाविक प्रवृत्ति वर्तते दुःखात् निवृत्ति सुख शांति प्राप्त्यर्थं सुखोपलब्ध्यार्थं नैक प्रकाराणां विचारं कुर्वन्ति जनाः। यद्यपि वेदाध्ययनं तपश्चर्या दर्शनादीनां नैक साधनानां सुख समृद्धि भवति, किन्तु मानवजात्याः स्वाभाविक वृत्ति वर्तते यत् सरलतम साधनं तेनैव प्रयोजनं सिद्ध्यते। अतः काठिन्येन यदि सिद्धि भवति तर्हि इष्टतमः नास्ति। अनेनैव एतादृशानां मार्गाणाम् अनुसन्धानं सततरूपेण प्रचलति यत् सरस साधारणरूपेण यस्य मार्गस्य प्राप्ति सुखार्थं भवेत् तदेव विचारणीयम्। अतः काव्यम् अनेनैव प्रसिद्धं यतोहि सरल मार्गरूपेणैव तस्य प्रवृत्ति। अतः प्राचीन कालादेव विद्वद्भिः विचार्यते यत् पाश्चात्यकाव्य समीक्षाः अपि कथयन्ति आर्ट फॉर आर्ट्स सेक। अस्याभिप्रायमिदं कला केवल कला के लिए इति सिद्धांतं न स्वीकृतवन्तः। अस्माकं मनीषिणाम् उद्देश्यमिदं यत् कला यद्यपि तस्य महत्त्वं पर्याप्तं तथापि तस्य सम्बन्धः केवलं भौतिकरूपेणैव वर्तते। बाह्यविषयाणां रूपेणैव केवलं संकुचित अर्थः वर्तते, अपितु हृदयपक्षे ये सम्बन्धः भवति तत्तु काव्ये एव भवति। यथा हि कथितं विश्रान्तिर्यस्य संभोगे सा कला न कलामता लीयते परमानंदे ययात्मा सा पराकला। अर्थात जिसकी उपयोगिता संभोग में ही समाप्त हो जाए वह कला कहलाने योग्य नहीं है, अपितु जिसके द्वारा आत्मानुभूति आत्मानंदानुभूति भवति, अर्थात आत्मा को परम आनंद की अनुभूति जिससे हो वही उत्कृष्ट कोटि का ज्ञान कला हो। भर्त मुने अभिमतं यत् काव्यस्य प्रयोजनं लोकस्य अनुरंजनाय पीडितजनानाम् अनुरंजनाय परिश्रान्तजनानां विश्रान्ति एव काव्यस्य मुख्य उद्देश्यं भवेत् इति भर्तमुनि स्वमतं प्रतिपादयति। कथितं च वेदविद्येतिहासानाम् आख्यानपरिकल्पनं विनोदजननं लोके नाट्यमेतद् भविष्यति। अग्रे दुःखार्तानां श्रमार्तानां शोकार्तानां तपस्विनां विश्रामजननं लोके
नाट्यमेतद् भविष्यति। अस्याभिप्रायं काव्यप्रयोजने स्वमतं प्रतिपाद्य विश्वनाथेनोक्तं यत् काव्यस्य सरलरूपं वर्तते, यतो हि अल्पमतिजनाः सुखपूर्वकं चतुर्वर्गाणां प्राप्ति कर्तुं सफला भवन्ति। अनेनैव पुरुषार्थचतुष्टयस्य प्राप्ति काव्ये माध्यमेन भवति इति काव्यप्रयोजनं प्रतिपादयति आचार्य विश्वनाथः। कथं? चतुर्वर्ग फल प्राप्ति सुखाद अल्पधियामपि काव्यादेव यतस्तेन तत्स्वरूपं निरूप्यते। काव्य माध्यमेन चतुर्वर्गस्य फल प्राप्ति। चतुर्वर्ग धर्म, धर्मानुसंधानम, अर्थ प्राप्ति स्वतः सिद्धा, धावकादीनां मेण्ठादिकवीनां काव्य माध्यमेन अर्थ प्राप्ति अभवत् पुराकाले। अनेनैव काम प्राप्ति, अर्थ प्राप्ति, तदनन्तरं मनुष्याणां कृते स्व इच्छापूर्ति लोकव्यवहारे, तदनन्तरम् आवश्यकतापूर्ति भवति। अतः कामपूर्ति अपि काव्यादेव संभवा। अनेनैव सतत फलानुसंधानेन ज्ञानेन अन्वेषणेन मति अनुसंधान रूपेण मोक्ष प्राप्ति स्वयमेव भवति। अतः धर्म, अर्थ, काम, मोक्ष इति चतुर्वर्गाणां प्राप्ति काव्यादेव सरसरूपेण कथितं च यदि दुग्ध शर्करा मिश्रित रूपेण काव्येन एव यदि चतुर्वर्ग प्राप्ति स्यात्, तदनन्तरं कठिन रूपेण दुष्कर ज्ञानेन वेदादि शास्त्रेषु कथं निमग्नाः भवन्ति जनाः। अतः काव्य माध्यमेन सरल रूपेण एव चतुर्वर्ग प्राप्ति भवति। काव्यस्य उपादेयता अनेनैव अग्निपुराणे अपि उक्तं, यतो हि संसारे मनुष्यजन्मं दुर्लभं, तदनन्तरं विद्या सुदुर्लभा। यदि विद्यापि चेत् प्राप्तुं शक्यते, तर्हि कवित्वं तु अति दुर्लभम्। कवित्व शक्ति, मेधा वा काव्यत्व शक्ति सुदुर्लभा। यतो हि पूर्वजन्म संस्कार वशात् प्रतिभा आचार्य जगन्नाथेन प्रतिभा रूपेण कथितम्। अतः अग्निपुराणे कथितं नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा, कवित्वं दुर्लभं तत्र शक्तिस्तत्र सुदुर्लभा। मम्मटेन विस्तारपूर्वकं काव्यस्य प्रयोजनं प्रतिपादितं। कथं? काव्यं यशसि अर्थकृते व्यवहारविदे शिवेत्तरक्षतये सद्य परनिर्वृत्तये कांता संमिततयोपदेशयुजे। काव्य माध्यमेन यश प्राप्ति भवति। कालिदासादीनां कवीनाम् अधुनापि यश शरीर रूपेण यश गाथा संसारे वर्तमाने
यश शरीर रूपेण ते कवयः जीवन्ति। अनेनैव अर्थकृते अर्थस्य प्राप्ति मेण्ठ कविदान्यां मेण्ठ कवि इत्यादीनाम् अर्थ प्रकृति अर्थ प्राप्ति भवति। अनेनैव व्यवहारस्य ज्ञानं लोक व्यवहारस्य ज्ञानं कथं भवति इति व्यवहार ज्ञानं काव्य माध्यमेनैव भवति। अनेनैव शिवस्य इतर इत्यर्थम् अशिव अशिवस्य प्राप्ति शिवेतर क्षतये अशिवस्य नाशः भवति क्षति भवति। अतः कल्याणस्य प्राप्ति अमंगलस्य नाशः इति काव्येन भवति। सद्य पर निर्वृत्तया सद्यैव सहसैव आनंद प्राप्ति भवति। अतः कथ्यते यत् काव्य माध्यमेन आनंद प्राप्ति सद्यैव शीघ्रमेव काठिन्यं न भवति शीघ्रमेव भवति। अनेनैव कांता संमिततयोपदेशयुजे उपदेशानां प्रकारत्रयम् प्रभु सम्मत सुहृद सम्मत कांता सम्मत। उपदेशाः प्रभु सम्मत यथा कथितं सत्यं वद धर्मं च अनेनैव आदेशात्मक भाषा तत्र प्रभु सम्मत उपदेशाः वर्तन्ते। सुहृद सदृशं मित्रवत् आज्ञा गुरूणां हि विचारणीयाः सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यम अप्रियम्। अनेनैव इदं कर्तव्यम् इदं न कर्तव्यम् इति मित्रवत् सम्मति। अनेनैव कांता सम्मित उपदेशः यथा एका रमणी स्वभर्तारं प्रेम पूर्वकं स्व आवश्यकतावशात् इच्छापूर्त्यर्थम् उपदेशात्मक रूपेण प्रेम्णा कथयति इति कांता सम्मित उपदेश है। अतः त्रिषु उपदेशेषु काव्यस्य उपदेशाः कांता सम्मित भवन्ति। अनेनैव आचार्येण कथितं कांता सम्मित तयोपदेशयुजे। अनेन प्रकारेण काव्यरचना यश प्राप्ते धनार्जनाय व्यवहार ज्ञानाय अमंगल विनाशाय सद्यः परमानंद प्राप्ते प्रीतमा समानम उपदेशार्थम भवति। अनेनैव आचार्येण मम्मटेन कथितम्। पाश्चात्य समीक्षकाः अपि काव्य प्रयोजन संबंधे स्व अभिमतं कथयन्ति। टू टीच टू प्लीज these are the poet's aim or at once to profit and amuse। काव्य द्वारा वाल्मीकि व्यास भास कालिदास भवभूति भारवी माघ श्रीहर्ष इत्यादीनां महाकवीनां साम्प्रतं यशः संसारे प्रसरति। अतः काव्यशास्त्रस्य अनुशीलनेन ब्रह्मानंद सहोदर आनंद प्राप्ति भवति। अतः मानव प्रवृत्ति स्वाभाविक रूपेण काव्ये
अनुशीलने अनुरक्तः भवति। अनेनैव काव्यस्य प्रयोजनविषये सर्वे आचार्याः स्वस्वमतान् प्रस्तुतं कुर्वन्ति। काव्यस्य रचना अतीव सरला, यद्यपि साहित्यविषये ज्ञानं, व्याकरणस्य ज्ञानं, कोशस्य ज्ञानम् अनेनैव बृहत्शास्त्राणां ज्ञानं यदा भवति तदैव साहित्यमर्मज्ञाः लक्षणग्रन्थानाम् अध्ययनं कुर्वन् श्रेष्ठकाव्यस्य निर्माणं कर्तुं समर्थाः भवन्ति। अनेन प्रकारेण काव्यस्य प्रयोजने अनेकाः आचार्याः स्वस्वविचारान् प्रकटयन्ति। अतः वयम् अस्मिन् विषये विशदचर्चारूपेण लक्षणग्रन्थे प्राप्नुमः। यथा साहित्यदर्पणे, ध्वन्यालोके, काव्यप्रकाशे, अनेनैव आचार्यजगन्नाथस्य रसगंगाधर लक्षणग्रन्थे, दण्डी, भामह इत्यादि वामन इत्यादीनां कवीनां ग्रन्थेषु काव्यस्य प्रयोजनं स्वस्वमत्यानुसारं प्राप्यते। अतः एतत्तु विचारणीयः है यत् केवलं चतुर्वर्गस्य प्राप्तिः एव नास्ति, अपितु सर्वत्र मेघदूते अपि कालिदासेनोक्तं प्रयोजनं विना मंदोपि न प्रवर्तते। अर्थात प्रयोजनं तो आवश्यकं, कश्चित् कार्यस्य कारणम् अपि आवश्यकं। कार्यं कारणं विना न भवति। प्रयोजनं विना किमपि कार्यं कर्तुं न शक्यते। अतः प्रयोजनम् आवश्यकं वर्तते। अनेनैव काव्यस्य प्रयोजनमपि सर्वे विद्वांसः स्वस्वमत्यानुसारं काव्यप्रयोजनं स्वग्रन्थेषु वर्णयन् परिभाषारूपेण, उद्देश्यरूपेण काव्यप्रयोजनं प्रतिपादयन्ति। अतः साहित्यकाराः अनेनैव स्वग्रन्थेषु प्रयोजनस्य प्रतिपादनम् आवश्यकम् अनुभवन्ति। इत्थं वयं चर्चां कुर्मः यत् श्रमार्थजनानां शोकार्थजनानां आनन्दप्राप्त्यर्थं नाटकस्य आविर्भावः अभवत्, रंगमञ्चस्य आविर्भावः अभवत्, दृश्यकाव्यस्य पात्रादीनां माध्यमेन, नाटकादीनां माध्यमेन समाजे प्राचीनकाले अनुरञ्जनाय साधनानि न भवन्ति स्म। अतः एव नाटकमाध्यमेन आनन्दप्राप्ति, दुःखार्तानां
श्रमार्तानां जनानां भवति। अतः दृश्यकाव्यस्य आविर्भावः अभवत्। अनेनैव कथादिषु प्रसङ्गेषु श्रव्यकाव्यस्य आविर्भावः अभवत्। अनेन प्रकारेण प्राचीनकालादेव चर्चा प्राप्ताः ग्रन्थेषु काव्यस्य विषये, काव्यप्रयोजनस्य विषये, काव्यलक्षणस्य विषये, काव्यभेदविषये। अतः प्रयोजनं प्रमुखं वर्तते। यतो हि प्रमुखरूपेण प्रयोजनस्य ज्ञानमपि आवश्यकम्। अतः प्रयोजन न भविष्यति तर्हि काव्यस्य निर्माणमपि न भविष्यति। तत्तु प्रयोजनं तु प्रथमम् आवश्यकं वर्तते। अनेन प्रकारेण कथितं च कालिदासेन सर्वाङ्गरूपेण काव्यस्य प्रयोजनं प्रतिपादितम्। आनन्दप्राप्ति तु मुख्यरूपेण अस्ति, किन्तु यशप्राप्ति, व्यवहारज्ञानम्, अर्थप्राप्ति, कामप्राप्ति, अमङ्गलस्य नाशार्थं सद्यः आनन्दप्राप्ति उपदेशरूपेणापि काव्यस्य प्रयोजनानि भवन्ति। अतः काव्यकाराः स्वमत्यानुसारं प्रतिभानुसारं स्वस्वग्रन्थानां निर्माणं कुर्वन्ति। अत्र लक्षणग्रन्थानां निरूपणम् अभवत्। तत्र प्रतिभारूपेण काव्यस्य सिद्धान्तानां प्रतिपादनम् अभवत्। तत्र लक्षणग्रन्थानाम् आधारीकृत्य लक्ष्यग्रन्थानां निर्माणम् अभवत्। यद्यपि प्राचीनकाले कवयः लक्षणग्रन्थेषु निपुणाः भवन्ति, तेषां ग्रन्थानुसारम् अपि लक्षणग्रन्थानां निर्माणम् अभवत्। यथा रघुवंश, रामायण, महाभारत इत्यादीनां ग्रन्थानाम् आधारीकृत्य लक्षणग्रन्थानां निर्माणम् अभवत्। अतः प्राचीनकाले कवयः लक्षणानां ज्ञानं प्राप्ति समर्थाः भवन्ति स्म, किन्तु कालान्तरे लक्षणग्रन्थानां लेखनम् आवश्यकम् अभवत्। तदनन्तरं काव्यकाराः लक्षणग्रन्थानां निर्माणं कर्तुं समर्थाः अभवन्। उपयोगरूपेण लोकोपयोगेन यद् ये जनाः काव्यं कर्तुम् इच्छन्ति, किन्तु लक्षणानां ज्ञानाभावो वर्तते, तत्र तु लक्षणग्रन्थानां लेखनकार्यं प्रारम्भम् अभवत्। अनेन प्रकारेण काव्यप्रयोजनस्य महत्त्वं प्रतिपादितम् इति अलम्।